Thank you घवेन्द्रार्य श्रीराघवेन्द्रार्य पाहि प्रभोरा श्री श्रीराघवेन्द्रभु श्रीराघवेन्द्रार्य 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 मां रक्ष भो नाशाय विज्ञानपूर्णाय सुज्ञानदात्रे नमस्ते गुरो आनन्दरूपाय नन्दात्मज श्रीपदम्भोजभाजे नमस्ते गुरु प्रदानेन कष्टप्रहाणेन शिष्टस्तुतश्रीपदम्भोज भूय क्रीडे भवत्पादपाथो जमाध्याय भूयोऽपि भूयो वयात् पाहि भू ग्रम्पिशाचादिकन्द्रावयित्वाशु सौख्यं जनानां तरोषिश भू ऊजत्कृपापूरपाथो निदेमङ्क्षुतुष्टोऽनुगृह्णासि भक्तान् विभो च्यूतमप्राणपादार्चनप्राप्तमाहात्म्यसम्पूर्णसिद्धेश भो ऋजुस्वभावाप्तभक्तेष्टकल्पतृरूपेश भूपादिवन्द्यप्रभो गम्यशस्ते विभाति प्रकृष्टं प्रपन्नार्तिहन्तर्महोदारभो क्लिप्तातिभक्तौ गकाम्यार्तदातर्भवाम्भोदि पारङ्गतप्राज्ञ भो भक्ताय माकान्तपादाब्ज उच्छाय लोके नमस्ते विभो ऐश्वर्यभूमन्महाभाग्यदायिन् परेशाञ्च कृत्यादिनाशिन् प्रभो च्यार्थभावेन भावेन लब्धोदय लब्धोदयश्रीकयोगेश भो पौर्वानलप्रख्यदुर्वादिदावानलैः सर्वतन्त्रस्वतन्त्रेश भो

साम्यार्थदानाय बद्धादराशेषलोकाय सेवानुसक्ताय भू खद्योतसारेषु प्रत्यर्तिसार्थेषु मध्यन्नमार्ताण्डबिम्बा भू पृष्टगर्वाम्बुशोषार्यमात्युग्रनं ब्राम्बुदेर्य मिनीनाथपो भोरामयद्वान्तविद्वंसनोद्धामदे दीप्यमानार्कबिम्बा भू त्कारदण्डाङ्ककाषाय पीनांक पीनाङ्कहंसाङ्क भो शकाण्डेश पाखण्ड वाक्काण्डतामिश्रमार्ताण्डः पाषण्ड भूमाणुभागं न विद्मस्त्वदन्तः सुसद्मैव पद्माधवस्यासि भो <laughs> ज्वराश क्षयात्याशुते पादपद्माम्बुलेशोऽपि भो जशत्वजीयैश्वलब्ध्यो रुचेतः समारूढमारूढपक्षोङ्गभू तुष्टाय सद्य प्रपन्नोऽसि भो रहस्यार्थविज्ञापनग्रन्थविस्तारलोकोपकर्तः प्रभो अङ्कुर्वरिणा मेयप्रभावोद्धरापादसंसारतो मां प्रभो पस्मारघोरादिकोग्रग्रहोचाटनोदग्रवीराग्र्यो धादिकद्वानविद्रावितानेकदुर्वादि गोमायुसङ्गात भो त्मादिमात्रर्णलक्ष्यार्थकश्रीपति ध्यानसन्नद्धति सिद्धभो तापत्रयप्रौढभादाभिभूतस्य भक्ति तस्य तापत्रयं हंसि भो धानत्रयप्रापकज्ञानदातस्त्रिधामाङ्घ्रिभक्तिं प्रयच्छ प्रभो द्र दारिद्र्ययोगेन योगेन सम्पन्नसम्पत्तिमा देहि भो धावन्ति ते नाम नामधेयाभिसङ्कीर्त्यनेन सामाशुवृन्दानि भो धानेक गतः साध्वसं संहरोदारभो त्वमेवेति माता त्वमेवेति मित्रं त्वमेवेत्यहं वेद्वि भूलस्तदुर्दैववर्णावलीकार्यलोपेऽपि भक्तस्य शक्तोऽसि भो ोऽस्मि संसारपाशेन तिङ्घ्रिं विना न्यागतिर्नित्यमेमि प्रभो भवे भजामि ह वाचा वदामि त्वदीयं पदं दण्डवत् स्वामि भो शुमान्योऽसि मत्या च तृत्या च मामद्यमान्यं कुरुद्रग्विभो कामये तन्न चापं ततस्त्वं शरण्यो भवत्येमि भो राजादिवश्यादिकुक्षिम्भरानेकचातुर्यविद्यासु मूढोऽस्मि भो अक्षेषु ते भक्तवर्गेषु कुर्वे कलक्ष्यं कृपापाङ्गलेशस्य माम् वारङ्गनाद्यूतचौर्यान्यदारतत्वाद्यवद्यत्वतो ना ना मां प्रभो

कम्म मारा निराकुर्वमन्दो हरिराङ्घ्रिरागोस्तु भो सन्मार्गसच्चास्त्रसत्सङ्गसद्भक्तिसुज्ञानसम्पत्तिमादेहि भो हास्यास्पदोऽहं समानेष्वकीर्त्यावाङ्घ्रिं प्रपन्नोऽस्मि संरक्ष भो लक्ष्मीविहीनत्वहेतोस्वकीयै सुदूरे कृतोऽस्मित्य भो मम करस्त्वं भवम्भोदिमज्जनानामिति त्वां प्रपन्नोऽस्मि भो कृष्णावदूतेन गीतेन मात्रक्षराद्येन गातास्तवेनेढ्यभो भो राघवेन्द्रार्य श्री राघवेन्द्रार्य श्रीराघवेन्द्रार्य पाहि प्रभो